ॐ नमो भगवते रुद्राय। ॐ नमस्ते रुद्रमन्यवभूतोतयिषभे नमः। नमस्ते अस्तु धन्वने बाहुभ्यामुतते नमः। या तयिषुः शिवतमा शिवम् बभूव ते धनुः। शिवा सरव्या तव तया नो रुद्रमृळय। या ते रुद्र शिवा तनोरघोरा पापकासिने। तया नस्तनुवाशन्तमया गिरिशन्ताभिचाकसेः। यामिषुम् गिरिशन्तहस्ते बिभर्षस्तवे। शिवाङ्गिरित्रताम् कुरु माहि पुंसे पुरुषम् जगतो। शिवेन वचसा त्वा गिरिशाच्छा वदामसि। यथा नः सर्वमिज्जगथ यक्ष्मगुम् सुमना असदो। अध्यवोचदधि भक्ता प्रथमो दैव्याभिषको। अहीगुश्च सर्वान् जम्भयन् सर्वाश्च यातु धान्यः। असव्यस्ताम्रो अरुणभुत बभ्रुः सुमङ्गलः। ते चेमागुम् रुद्रा अभितो दिक्षु। सिता सहस्रसो वैशागुम् हेणयीमहे। असव्योऽवसर्पति नीलग्रीवो विलोहितः। उतैनम् गोपा अदृशन्नदृशन्नुदहार्यः। उतैनम् विश्वा भूतानि सदृष्टो मृडयातिनः। नमो अस्तु नीलग्रीवाय सहस्राक्षाय मेढुषे। अथो ये अस्य सत्त्वानो हन्तेभ्यो करन् नमः। प्रमुञ्च धन्वनस्त्वमुभयोरात्र्योर्ज्याम्। याश्च ते हस्त इषवः पराता भगवो वप। अवतत्य धनुस्त्वगुम् सहस्राक्षस्य ते क्षुधे। निशीर्य शल्यानाम् मुखा शिवो नः सुमना भव। विद्यम् धनुः कपर्दिनो विशल्यो बाणवागुम् भृता। अनेशन्नस्येषव आभुरस्य निषङ्गतिः। या ते हेतिर्मेढुष्टमहस्ते बभूव ते धनुः। तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुज। नमस्ते अस्त्वायुधायानातताय दुष्टवे। उभाभ्यामुत ते नमो बाहुभ्याम् तव धन्वने। परिते धन्वनो हेतिरस्मान् वृणक्तु विश्वतः। अथो य इषुनिस्तवारे अस्मन्निधेहितम्। नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः। नमो हिरण्यवाहवे सेनान्ये दिशां च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः सस्पिञ्जराय विषीमते पथीनां पतये नमो नमो बभ्रुषाय विव्याधिने नानां पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो नमो भवस्य हेचै जगतां पतये नमो नमो रुद्राय तथाविने क्षेत्राणां पतये नमो नमः सूताय हन्त्याय वदानां पतये नमो नमः रोहिताय स्थपतये वृक्षाणां पतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नमो भुवन्तये वारिवस्कृताय औषधीनां पतये नमो नम उच्चैर्घोषाय क्रन्दयते पत्तीनां पतये नमो नमः कृत्स्नभीताय धावते सत्त्वनां पतये नमः। नमः सहमानाय निव्याधिन आव्याधिनीनां पतये नमो नमः ककुभाय निषङ्गिणे स्तेनानां पतये नमो नमो निषङ्गिण इषुधिमते तस्कराणां पतये नमो नमो वञ्चते परिवञ्चते सायोनां पतये नमो नमो निचेरवे परिचयारण्यानां पतये नमो नमः सृकाभिभ्यो जिगागुंसद्भ्यो मुष्णतां पतये नमो नमोऽसिमद्भ्यो नक्तञ्जरभ्रप्रकृन्तानां पतये नमो नमः उष्णेक्षिणे गिरिचराय कुलुञ्चानां पतये नमो नमः इषुमद्भ्यो दन्वाविभ्यश्च वो नमो नम आतन्वानेभ्यः प्रतिददानेभ्यश्च वो नमो नम आयच्छद्भ्यो विसृजद्भ्यश्च वो नमो नमोऽस्यद्भ्यो विद्यद्भ्यश्च वो नमो नम आसीनेभ्यश्च। प्राणेभ्यश्च वो नमो नमस्वद्भ्यो जाग्रद्भ्यश्च वो नमो नमस्तिष्ठद्भ्यो दावद्भ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमो अश्वेभ्यो स्वपतिभ्यश्च वो नमः। नम आव्याधिनेभ्यो विविद्यन्तेभ्यश्च वो नमो नम उगणाभ्यस्तृगुंहरेभ्यश्च वो नमो नमो वृक्षेभ्यो गृत्सपदिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपदिभ्यश्च वो नमो नमो।